इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितः। अथ वार्ताः। रेलमन्त्रालयेन ओडिशायाः बालासोर जनपदे संजाते दुर्दान्त रेल दुर्घटनामाधृत्य केन्द्रीय अन्वेषण विभागं निरीक्षणाय निवेदनं कृतमस्ति। वार्ताहरैः सह संवादं कुर्वन् रेलमन्त्री अश्विनी वैष्णवः प्रोक्तवान् यत् रेलपरिषदा दुर्घटनायाः कारणानाम् अभिज्ञातुम् उपस्थितजनानां दायित्वहीनतामभिलक्ष्य केन्द्रीय अन्वेषण विभागं निरीक्षणं कर्तुं निवेदनं कृतवान् अस्ति। ओडिशायाः मुख्यसचिवः प्रदीप जैना प्रोक्तवान् यत् अस्यां दुर्घटनायां मृतकानां संख्याः 75-200 सञ्जाताः। असौ प्रोक्तवान् यत् तेषु जनेषु 88 जनाः अभिज्ञापिताः। अन्येषां जनानाम् अभिज्ञानाय प्रयासः सजवं प्रवर्तते। गतरात्रौ केन्द्रीय स्वास्थ्य एवं परिवार कल्याण मन्त्री मनसुख मांडविया, रेलमन्त्री अश्विनी वैष्णवः, शिक्षामन्त्री धर्मेन्द्र प्रधाना च व्रणितानां स्वास्थ्यमभिलक्ष्य कटकस्य SSB चिकित्सालये सम्प्राप्ताः। ओडिशायाः मुख्यमन्त्री नवीन पटनायकः पुरी, भुवनेश्वरं, कटकश्च नगरेभ्यः कोलकातां प्रति गमनागमनाय निःशुल्कं यातायात सौविध्यानां घोषणां विहितास्ति। यातायातं सामान्यं कर्तुं सेवा इयं प्रचलिष्यति। गतरात्रौ राष्ट्रपतिः द्रौपदी मुर्मुः सूरीनाम देशस्य राजधान्यां परामरिबो सम्प्राप्ता। सूरीनाम देशस्य राष्ट्रपतिना चन्द्रिका प्रसाद संतोखी वर्यया प्रेषितं आमन्त्रणं स्वीकृत्य सा तत्रत्य सम्प्राप्ता। ध्यातव्यमस्ति यत् राष्ट्रपतिः द्रौपदी मुर्मुः सूरीनाम सर्विया देशयो षड्दिवसीय यात्रारतो वर्तते। इयं यात्राम् ऐतिहासिकं महत्वं सन्धारयति। सा अद्य सूरीनाम देशे भारतीयानाम् आगमनस्य 150वें वर्षपूर्त्यवसरे श्रीमती मुर्मुः मुख्यातिथित्वेन स्थानं भजिष्यति। तया सह साध्वी निरञ्जन ज्योतिः एवं संसद सदस्या रमादेवी इत्येतावपि भविष्यतः। स्वीय यात्रायाः द्वितीये चरणे राष्ट्रपतिः अलेक्जेंडर वूसिक इत्यस्य आमन्त्रणम् आलक्ष्य बुधवासरात् सर्बियायाः यात्रां विधास्यति। इयम् उभयो देशयो मध्ये राष्ट्राध्यक्षस्य प्रथमा राजकीय यात्रा भविष्यति। केन्द्रसर्वकारेण मणिपुरे हिंस्रघटनानाम् अन्वेषणार्थम् एकः निरीक्षणायोगः नियुक्तः। त्रिसदस्यीय आयोगस्य नेतृत्वं गुवाहाटी उच्च न्यायालयस्य पूर्व मुख्य न्यायाधीशः अजय लांबा करिष्यति। आयोगे सदस्यरूपेण सेवानिवृत्तः IAS अधिकारी हिमांशु शेखरदासः, सेवानिवृत्तः IPS अधिकारी आलोक प्रभाकरः चापि स्तः। अयम् आयोगः हिंसायाः कारणानां निरीक्षणं करिष्यति। गतदिवसे बिहारे गंगा नदी तटे निर्माणाधीन सेतुः एकः भागः अपतत्। अगवानी घाट सुल्तानगंज सेतु परियोजनान्तर्गतं खगडिया भागलपुर जनपदयोः मध्ये सम्पर्क मार्गमभिलक्ष्य अयं सेतुः निर्माणाधीनः आसीत्। भागलपुर जनपदस्य कार्यवाहकः जनपदाधिकारी कुमार अनुरागः प्रोक्तवान् यत् अस्यां घटनायां कोऽपि जनाः आहताः न सन्ति। भारतेन ह्यः दक्षिण कोरियायाः ये चे ओन नगरे प्रथमे दिने स्वर्णपदकद्वयं समेत्य त्रीणि पदकानि विजित्य एशिया अण्डर 20 एथलेटिक्स इति स्पर्धायाः शुभारम्भः कृतः। रेजवाना मलिक हीना महिलानां 400 मीटर परिमितं धावन क्रीडा प्रतिस्पर्धायां स्वर्णपदकं विजितवती। पुरुषाणां लौहचक्र प्रक्षेपण क्रीडायां भारत प्रीत सिंहः स्वर्णपदकं लब्धवान् इति वार्ताः।